सर्वेषां नमो नमः। मम नाम डॉक्टर पेद्दिंडी सूर्यसत्य श्रीनिवासः। भारतीय विद्याभवन ताडेपल्लिगुडुम मध्ये संस्कृत अध्यापकः अस्मि। अहम् इदानीं अष्टमी कक्षा संबंधी अष्टमी कक्षायां प्रथम पाठे चतुर्थ श्लोकम पंचम श्लोकम च अहम् पाठयामि। पाठस्य नाम किम्? सुभाषितानि। सुभाषितानि, सुभाषितम्, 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 सुभाषिते, सुभाषितानि, बहुवचनम्। पाठस्य नाम सुभाषितानि। अस्मिन् पाठ्यांशे प्रथम द्वितीय तृतीय श्लोकाः वयं ज्ञातवन्तः। इदानीं चतुर्थ श्लोकं पठिष्यामः। चतुर्थ श्लोकं किमस्ति? पीत्वा रसन्तु कटकं मधुरं समानं माधुर्यमेवाजनयेन्मधुमक्षिकासौ संतस्तदैव समसज्जन दुर्जनानां श्रुत्वा वचः मधुरसोक्तरसं सृजन्ति। एकवारं पश्यन्तु ध्यानेन। पीत्वा रसन्तु कटकं मधुरं समानं माधुर्यमेवाजनयेन्मधुमक्षिकासौ संतस्तदैव समसर्जन दुर्जनानां श्रुत्वा वचः मधुरसोक्तरसं सृजन्ति। किं श्लोकः पुनः पठामि? पीत्वा रसन्तु कटकं मधुरं समानं माधुर्यमेवाजनयेन्मधुमक्षिकासौ संतस्तदैव समसर्जन दुर्जनानां श्रुत्वा वचः मधुरसूक्तरसं सृजन्ति। इदानीं पदविभागं कुर्मः। पीत्वा रसं तु कटुकं मधुरं समानं माधुर्यं एव जनयेत् मधुमक्षिका असौ संतः तदैव समसज्जन दुर्जनानां श्रुत्वा वचः मधुरसूक्तरसं सृजन्ति। पदविभागः। इदानीम् अन्वयं पश्यामः। द्वितीयपादे किमस्ति? मधुमक्षिकासौ अस्ति। उल्टा करोतु। असौ मधुमक्षिका, मधुमक्षिकासौ, मधुमक्षिका असौ। असौ प्रथमम् आनयतु। असौ मधुमक्षिका, असौ मधुमक्षिका कटुकं मधुरं रसं समानं पीत्वा माधुर्यमेव जनयेत्। किं? पुनः वदामि। पीत्वा रसन्तु कटुकं मधुरं समानं माधुर्यमेव जनयेन्मधुमक्षिका असौ। पंक्तिद्वयं, प्रथम पंक्तिद्वयं अन्वयं पश्यामः। असौ मधुमक्षिका कटुकं मधुरं रसं समानं पीत्वा माधुर्यं एव जनयेत्। अवगतं किल? अनन्तरं पंक्तिं पश्यामः। तृतीयः, तृतीयं, चतुर्थं। संतस्तदैव समसर्जन दुर्जनानां श्रुत्वा वचः मधुरसूक्तरसं सृजन्ति। तदैव संतस्तदैव, उल्टा, तदैव संतः, तदैव संतः अनि तीसुकोवाले। संतस्तदैव श्लोके अस्ति, अन्वये एवं करणीयम्, उल्टा करणीयम् अत्र। तदैव संतः एवं करणीयम्, संतस्तदैव अस्ति, एतद् उल्टा। तदैव संतः, तदैव संतः समसज्जन दुर्जनानां वचः श्रुत्वा मधुरसूक्तरसं सृजन्ति। मधुरसूक्तरसं एव सृजन्ति, एतद् अन्वयः। पुनः पश्यामः। तदैव संतः समसज्जन दुर्जनानां वचः श्रुत्वा मधुरसूक्तरसं एव सृजन्ति। अवगतं किल?
संतस तदैव उल्टा तदैव संतः एज इट इज समसज्जन दुर्जनाना वच श्रुत्वा मधुर सूक्त रसम एव सृजन्ति। नाम तृतीय पंक्तौ प्रथम पदम अस्ति संतस्तदैव तद उल्टा करोतु अन्यत् सर्वं एवं साक्षात् उदतु चिंता नास्ति। पश्यतु पंक्तिं पश्यामः संतस्तदैव समसज्जन दुर्जनानां श्रुत्वा वचः मधुर सूक्त रसं सृजन्ति तदैव संतः उल्टा మిగిలినంతా కూడా యాజ్ ఇట్ ఈస్ తదైవ సంతః సమసజ్జన దుర్జనానాం శ్రుత్వా వచః మధుర సూక్త రసం అత్ర ఏవ యాడ్ కరదు ఏవ సృజంతి బ్రాకెట్ మధ్య భవతి తదైవ సంతః సమసజ్జన దుర్జనానాం వచః శ్రుత్వా శ్రుత్వా వచః యాజ్ ఇట్ ఈస్ లిటిల్ బిట్ చేంజ్ ఇన్ దిస్ లైన్ ఉల్టా श्रुत्वा वचः इज देयर इन श्लोके आई हैव टू अन्वय क्रमे एवं करणीयं वचः श्रुत्वा मधुर सूक्त रसं एव सृजन्ति तदैव संतः समसज्जन दुर्जनानां वचः श्रुत्वा मधुर सूक्त रसं एव सृजन्ति इति अन्वयः। संपूर्ण श्लोकस्य संपूर्ण अन्वयं पश्यामः इदानीं इदानीं पश्यामः असौ मधुमक्षिका कटुकं मधुरं रसं समानं पीत्वा माधुर्यमेव जनयेत् तदैव संतः समसज्जन दुर्जनानां वचः श्रुत्वा मधुर सूक्त रसं एव सृजन्ति इति अन्वयः। इदानीं अर्थं पश्यामः मधुमक्षिका कटुकं मधुरं समानं पीत्वा नाम पीत्वा नाम आफ्टर ड्रिंकिंग किं वाट आफ्टर ड्रिंकिंग हनी विच टाइप ऑफ हनी ग्लिटर हनी एंड स्वीटेस्ट हनी दे आर टेकिंग बट दे आर making to that glitter honey to sweet honey. It is the good job of the honeybee. Like that good people also, they are listening good and bad. Samasajjana durjananam vachaha srutva. Ante, sajjananam durjananam vachaha samam srutva. Ichardha. Fini, వాళ్ళు ఏం చేస్తారు అంటే మధుర సూక్త రసం ఏవ సృజంతి మిఠావాణి మధుర వాణి ఏవ సృజంతి సృజంతి నమ జనయేత్ జనయేత్ నమ నిర్మాణం కరోతి ఇత్యర్థ జనయేత్ నమ కహ అర్థ నిర్మాణం కురు కిం నిర్మాణం కురువంతి మాధుర్య రసం నమ మాధుర్య మధురం దే నిర్మాణం కురువంతి కే మధుమక్షికాహ అండర్స్టాండ్ కిలా ఐ థింక్ అండర్స్టాండ్ నమ ఇదానిం పునః పశ్యామః అర్థః మధుమక్షిక కటుకం మధురం చ సమానం స్వీకృత్య సంగృహ్య తదా అనంతరం తదు కటుకం మధురమపి మధురం నమ మాధుర్య మధురం జనయంతి నిర్మాణం కుర్వంతి నమ చేంజ్ కుర్వంతి तदेव सत्पुरुषाः दुर्जनानां वचः अपि श्रुत्वा तद् मस्तिष्के न स्थापयन्ति ते कदापि न चिन्तयन्ति ते सदा एव सत्यं तदेव सम्यक् एव वचनं ते वदन्ति नाम सद्वचनानि एव वदन्ति चर्दा मधुरसूक्तरसं मधुरवाणी एव ते वदन्ति इच्छा सूक्ति नाम सूक्ति नाम सद्वचनम् सद्वचनानि एव ते वदन्ति कदापि ते अन्यद्वचनानि पौरुषवाक्यानि वा पुरुषवाक्यं वा कदापि न वदन्ति लाइक हनी बी हनी मधुमक्षिकावत् अवगतं किल अनन्तरं
अन्यत् श्लोकं पश्यामः पश्यामः विहाय पौरुषं यो हि दैवमेवावलम्बते प्रासादसिंहात् प्रासादसिंहवत् तस्य मूर्ध्नि तिष्ठन्ति वायसाः पुनः पठामि विहाय पौरुषं यो हि दैवमेवावलम्बते प्रासादसिंहवत् तस्य मूर्ध्नि तिष्ठन्ति वायसाः पश्यन्तु अत्र विहाय विहाय पौरुषं यो हि दैवमेवावलम्बते प्रासादसिंहवस्तस्य मूर्ध्नि तिष्ठन्ति वायसाः पुनः पठामि विहाय पौरुषं यो हि दैवमेवावलम्बते प्रासादसिंहवस्तस्य मूर्ध्नि तिष्ठन्ति वायसाः अन्वयं पश्यामः यः पौरुषं विहाय दैवमेव हि अवलम्बते प्रासादसिंहवत्तस्य मूर्ध्नि वायसाः तिष्ठन्ति पुनः पश्य पुनः वदामि अन्वयम् यः पौरुषं विहाय दैवमेव हि अवलम्बते प्रासादसिंहवत्तस्य मूर्ध्नि वायसाः तिष्ठन्ति यः यः नाम एवरैते यः यौ ये यं यौ यान् येन याभ्यां यस्मत् शब्दं कदंडि प्रथम एकवचनं यः यः एवरैते पौरुषं विहाय पौरुषं नाम कः अर्थः परिश्रम इत्यर्थः परिश्रमं विहाय श्रम प्रवृत्तिं विहाय विहाय नाम आफ्टर लिविंग విడిచిపెట్టి అని అర్థం అంటే శ్రమ పడడం అనేటువంటిది శ్రమ పడడము అనేటువంటి దాన్ని విడిచిపెట్టి దైవమేవహి అవలంబదే దైవమేవహి అవలం దైవం నా మాత్ర దైవం నా అదృష్టం ఇచ్చర్ధ స్వీకరణీయః అదృష్టం పశ్యతి ఏదో లక్ ఉంటుంది ఈ లక్ ఇస్ దేర్ సో వి కెన్ రీచ్ ఏ చింతయంతి నామ ఏ పౌరుషం విహాయ దైవ అవలంబదే నామ అదృష్టే ఏవ ఏ విశ్వాసం కుర్వంతి నామ పరిశ్రమం విహాయ అదృష్టే ఏ విశ్వాసం కుర్వంతి తే కదాపి విజయం న ప్రాప్నువంతి చర్దః దోస్ ఆర్ ద లివింగ్ ద హార్డ్ వర్క్ అండ్ దే దోస్ ఆర్ ద బిలీవింగ్ దేర్ లక్ దే వోంట్ గెట్ సక్సెస్ ఇన్ దేర్ ఎంటైర్ లైఫ్ ఇట్ ఈస్ ద మీనింగ్ ఆఫ్ ఫస్ట్ లైఫ్ ఎవరైతే కష్టం చేయడం మానేసి పరిశ్రమ చేయడం మానేసి కష్టపడడం మానేసి అదృష్టాన్ని నమ్ముతూ అలా కూర్చుంటూ ఉంటారో వారికి జీవితంలో ఎప్పుడు కూడా విజయం అనేటువంటిది రాదు సత్తువులా తయారవుతారు నిస్సత్తువులా తయారవుతారు అని అర్థం అదేవిధంగా సింహము సింహ అత్యంత బలశాలి సింహ మృగరాజ వయం జ్ఞాస్యామ వయం జ్ఞాతవంత సర్వే नाम सिंहस्य बहु शक्तिरस्ति इत्यर्थः सिंहं किमपि कर्तुं शक्यते तादृश सिंहमपि यदि परिश्रमं विहाय तूष्णीं तिष्ठति तर्हि वायसाः वायसाः नाम काकाः क्रोस् काकाः काकाः आगत्य शिरसि तिष्ठन्ति इति अर्थः सा द्वितीय द्वितीय पंक्तिः प्रथम पंक्ते प्रथम पंक्त्याः उदाहरणं दत्तवान् किम् उदाहरण परिश्रमं विहाय यः अदृष्ट अदृष्टे विश्वासं भवति लक् अदृष्टे वा विश्वासं भवति दैवे विश्वासं भवति परिश्रमं न कृत्वा विश्वासं कुर्वन्ति ते कदापि विजयं न प्राप्नुवन्ति एतस्य उदाहरणं दत्तवान् कविः प्रासादसिंहवत्तस्य मूर्ध्नि तिष्ठन्ति वायसाः सिंहवत् सिंह प्रासादसिंहवत्तस्य मूर्ध्नि वायसाः तिष्ठन्ति सिंहं यक्क एमी चेयकुंडा अला कूर्चुनि अनुकोंडि एमी चेयकुंडा परिश्रम एमी चेयकुंडा उंटे गनुक काकुलु वच्चि तन नेत्ति मीद कूडा वालि कूर्चुंटायि अनि अर्थं अवगतं कदा धन्यवादः साधयामि।